सर्वेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। नीराजनं दर्शयामि नीराजनानन्तरं शुद्धाचमनीं समर्पयामि। नमस्करोमि नमः पार्वतीपतये हर हर महादेव। जय बोलो राम भक्त हनुमान की जय। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। सुवर्ण दिव्य मंत्र पुष्पांजलि समर्पयामि। ईशान सर्व विद्यानामीश्वर सर्वभूतानां ब्रह्माधिपतिर् ब्रह्मणोऽधिपतिर् ब्रह्मा शिवो मे सदा शिवं प्रार्थना नमस्कारान् समर्पयामि। ओं भवाय देवाय नमः शर्वाय देवाय नमः ईशानाय देवाय नमः पशुपते देवाय नमः रुद्राय देवाय नमः उग्राय देवाय नमः भीमाय देवाय नमः महते देवाय नमः भवस्य देवस्य पत्नी नमः सर्वस्य देवस्य पत्नी नमः ईशानस्य देवस्य पत्नी नमः पशुपते देवस्य पत्नी नमः रुद्रस्य देवस्य पत्नी नमः उग्रस्य देवस्य पत्नी नमः भीमस्य देवस्य पत्नी नमः महतो देवस्य पत्नी नमः भवन् देवं तर्पयामि शर्वं देवं तर्पयामि ईशानं देवं तर्पयामि पशुपतिं देवं तर्पयामि रुद्रं देवं तर्पयामि उग्रं देवं तर्पयामि भीमं देवं तर्पयामि महान्तं देवं तर्पयामि भवस्य देवस्य पत्नी तर्पयामि सर्वस्य देवस्य पत्नी तर्पयामि ईशानस्य देवस्य पत्नी तर्पयामि पशुपते देवस्य पत्नी तर्पयामि रुद्रस्य देवस्य पत्नी तर्पयामि उग्रस्य देवस्य पत्नी तर्पयामि महतो देवस्य पत्नी तर्पयामि। तर्पयित्वा तत्पुरुषाय रुद्रगायत्रीं जपेत्। ओं नमो भगवते आञ्जनेयाय ओं नमो भगवते आञ्जनेयाय ओं नमो भगवते आञ्जनेयाय ओं नमो भगवते आञ्जनेयाय ओं नमो भगवते आञ्जनेयाय। अनेन रुद्रगायत्री जपेन तृतीयवा रुद्राभिषेकेन ध्वरं परमेश्वर अर्पणमस्तु। तृतीयवा रुद्राभिषेकान्तरं चतुर्थवा रुद्राभिषेकं करिष्ये। चण्डीश्वराय नमः। निर्माल्यं विसृज्य పెద్ద బక్కిడిదే మరి చిన్న బక్కిడిదే भोर्भुवस्वश्चण्डीश्वराय नमः। निर्माल्यं विसृज्य सद्योजातं प्रपद्यामि आवाहयामि। सद्योजाताय वै नमो नमः आसनं समर्पयामि। भवे भवेनेति पाद्यं समर्पयामि। अति भवे भवस्वमामर्घ्यं समर्पयामि। भवोद्भवाय नमः आचमनीं समर्पयामि। वामदेवाय नमः स्नानम्। ओं नमो भगवते रुद्राय ओं नमस्ते रुद्रमन्यवभूतो दैशवे नमः। नमस्ते अस्तुधन्मने बाहुभ्यामुदते नमः। या दैश शिवतमा शिवं बभूवते धनुः शिवाशरव्याजातवतजानोर्द्रमणया या ते रुद्र शिवा तनूरघोरा पापकाशिनी यानस्तनुभाषन्तमजागिरिसन्ताभिचाकसीः यामिषङ्गिरिसन्तहस्तेऽपि फर्शस्तवे शिवाङ्गिरिकृताङ्गुर्माहिं ते पुरुषं जगतु शिवेन वचसात्मागिरिसाच्छावदामसि यथा न सर्वमिज्जगदक्षुंहनाहतु अध्यापोचदति वक्ता प्रथमो दैव्योऽभिषकु अहीपुष्ट सर्वाञ्जं भजन् सर्वाञ्चराजुधान्यः असौ यस्ताम्रो अरुणोदमभृतमङ्गलः ये चेमागं रुद्राभितो दिक्षुदृतातः तृतोऽभिषाकं हेडयेमहे असौ जो वसर्पतिनीलग्रीवो विलोहितः उदैनं गोपादृशन्नदृशन्नदः आर्यः उदैनं विश्वा भूतां सदृष्टामडयातनः नमोऽस्तु नीलग्रीवार्धः त्राक्षाणविजिते भोजे सद्दानो हन्तेभ्यो नमः प्रमुच्य सर्वस्वभयोरार्चयोर्ज्ञान् याश्च देयते शिवपराधा भगवोपा अवतत्य सनुत्पकं दहत्राक्षसिते तिथे श्रीहिल्याना मुखा शिवोनुत्तमना भव विद्यन्धनुक्कवर्तिनो विशल्योपानुबन्धा नेशन्नस्येष आभरस्य संगतिः याते हेतर्मेढुत्तमहन्ते बभूवते धनुः यास्मान् विश्वदत्तमचक्षुजावरभुज मस्ते अस्त्वारिधाजाना तथा शिष्टवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्मने परिचेधन्मनो हेतरस्मान्नक्ति विश्वतः अधोये शिथिस्तवारे अस्मन्निधे हितं मस्तेस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे तेन अन्यध्यान् जपतले नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां सस्मिञ्जराजत्तुषीमतेऽवधीनां पतले नमो नमो बभ्रुजाय विव्यासिनेन्नानां पतले नमो नमो हरिकेशायोपवीतने पुष्टानां पतले नमो नमो भवस्य हेत्यै जगतां पतले नमो नमो रुद्राय तथा विनयक्षेत्राणां पतले नमो नमो सूताय हन्त्याय नमो नमो रोहिताय सबतले वृक्षाणां पतले नमो नमो मन्त्रणे वाणिजाय कक्षाणां पतले नमो नमो भवन्तरे पतले नमो नमो उच्चैर्घोषाय क्रन्दरदेवतीनां पतले नमो नमः कृस्रवीतार्धावते सत्वनां पतले नमः नमः सह महाराजनि व्याधिन आव्याधिनीनां पतले नमो नमः ककुभायनि शङ्गिरे
तेनानाम्बतरे नमो नमो निशङ्गिण इधमदेस्कराणाम्बतरे नमो नमो वञ्चते परिवञ्चते साजूनाम्बतरे नमो नमो परिचरायारण्यानाम्बतरे नमो नमः सृगाभिभ्यो जिघाभिं दद्भ्योमष्टदाम्बतरे नमो नमो दिवद्भ्योरक्तन्दरभ्यप्रभुञ्जानाम्बतरे नमो नमः उष्णीशिने गिरिचरारिकुलुञ्जानाम्बतरे नमो नमः ईशमध्यो भो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च भो नमो नमः आदिच्छद्भ्यो सूर्यद्भ्यश्च भो नमो नमो अस्यद्भ्यो विद्युद्भ्यश्च भो नमो नमः शयानेभ्यश्च भो नमो नमः त्वबद्भ्यो जाग्रद्भ्यश्च भो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च भो नमो नमः सभाभ्यश्च भावतिभ्यश्च अश्वेभ्यो अश्वपतिभ्यश्च भो नमः मा व्याधिनीभ्यो युज्यन्तीभ्यश्च भो नमो नमो गुणाभ्यद्रुमतीभ्यश्च भो नमो नमो वृक्षपतिभ्यश्च भो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च भो नमो नमो गणेभ्यो गणपतिभ्यश्च भो नमो नमो विरूपेभ्यो भो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च भो नमो नमो ऋषिभ्यो हृदयेभ्यश्च भो नमो नमो हृदयेभ्यो हृदयेभ्यश्च भो नमो नमः सेना भो नमो नमः क्षत्रुभ्यः संग्रहीतृभ्यश्च भो नमो नमः सक्षभ्यो रथकारेभ्यश्च भो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च भो नमो नमः पुञ्जिष्टेभ्यो भो नमो नमः ईशकृद्भ्यो जन्मकृद्भ्यश्च भो नमो नमो मृगैभ्यः स्वनिभ्यश्च भो नमो नमः श्वभ्यः स्वपतिभ्यश्च भो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च चितिकण्ठाय च नमः कपर्दिने च व्यक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च नमो मीढुष्टमाय च यशमते च नमो हरस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च नमो अग्रियाय च प्रथमाय च नमः आशवे च धीराय च नमः शीघ्रियाय च शीघ्राय च नमो ऊर्म्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च नमो जघन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिहर्याय च नमो याम्याय च क्षेम्याय च नमो वर्वर्याय च नमः श्लोक्याय च अवसान्याय च नमो वर्ण्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषे नमः शूराय च विन्दसे च नमो गोत्रम् गोत्रोद्भवस्य श्रीनिवासराव नामधेस्य सुभाषिनी नामधेस्य साई रोहित नामधेस्य उन्नत उद्योग प्राप्त्यर्थं विदेशीयान प्राप्त्यर्थं श्री रुद्रात्मेत प्रसन्नांजनेय स्वामी देवता प्रीत्यर्थं पाल्पोषारा अక్కడ वर्ष्याय नमो मेघ्याय विद्युत्याय नमः ईध्याय दप्याय नमो वात्याय रेश्म्याय नमो वास्तव्याय हर ओम हर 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 नमः सोमाय रुद्राय नमस्ताम्राय शंगाय पशुपतये नमो उग्राय भीमाय नमो अग्रे वधाय दूरे वधाय नमो हन्त्रे हनीयसे नमो वृक्षेभ्यो नमस्ताराय नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थाय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आचार्याय च लाद्याय च नमः शिष्याय च नमः शिखत्याय च प्रभाष्याय च नमः हिरण्याय च प्रपत्याय च नमः किकुंशलाय च क्षयनाय च नमः कपर्दिने च बलस्तरे च नमो गोष्ट्याय च नमस्तल्व्याय च गेष्ट्याय च नमः काट्याय च गह्वरहेष्ट्याय च नमो हरदय्याय च निवेश्याय च नमः पागुं सव्याय च रजस्याय च नमः शिष्याय च लोप्याय च लोप्याय च नमः ऊर्व्याय च शूर्ण्याय च नमः पर्ण्याय च वर्णशद्याय च नमो भगुरवाणाय च अभिघ्नते च नमः आक्षिदते च प्रक्षिदते च नमो वक्रिकेभ्यो मूर्धयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्मत्येभ्यो नमः आनिरहतेभ्यो नमः आमीवत्येभ्यो प्रापे अन्धसत्पदे दरिद्रनीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चराममृदु याते रुद्र शिवा धनु शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी दजानो मणदीपते इमागं रुद्रार्धपदेकवर्धिने क्षयद्वीराज प्रभरामहे मतिं यथा नश्यमसद्पदे चतुष्पदे विश्वं दुष्टङ्ग्रामे मृडानो रुद्रोतनो मयत्प्रतिक्षयद्वीराज नमसा विधेमते यच्छञ्जयोच्चमनुराजते पिता ददस्यामतवर्धप्रणीतौ मानो महान्तमतमानोऽर्भकं मानवक्षन्तमतमानमुक्षितं मानोवधेः पितरं मोदमातरं प्रियामानश्चनुवोरुद्रीरितः मानस्तोकेतन यमानादिमानो गोषमानोऽत्यजुरीरितः वीरान्मानो रुद्रभामितोऽवधे हविस्मन्तो नमता विधेमते आरात्ते गोघ्नमुतपूरुषघ्ने क्षयद्वीरार्जुं नमस्ते अस्तु रक्षा च नोऽसृजव प्रोक्षथा च नश्शर्म यच्छद्वरः स्तु हि श्रुतङ्गर्तसदयुवानं मृगन्न भेममुपहत्वमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्यवपन्तु सेना परिणो रुद्रस्य हेतिर्वणक्यवृत्पेशस्य दुर्मतिरघायोः अवस्थिरामखबद्धश्चनुष्टमीढस्तोकायतनयाय मुनया मीढश्चमजिवतमजिबोनः समना भव परमे वृक्ष आरुधन्धारिकृतिम्बसान आचर विनाकं विभ्रदागहि विकृतविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकं हेतजोऽन्यमस्मन्यवपन्तुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतजः तासामीशानो भगवः पराचीनामुकाकृधि सहस्राणि सहस्रजो ये रुद्रा अधिभूम्यां तेषागं सहस्रजो जने वधन्वान् अस्मिन् महत्यर्णवेऽन्तरिक्षे भवाधि
नीलग्रीवा शितिकण्ठाः सर्वासाः क्षमातुराः शितिकण्ठादिवगुं रुद्रा उपसृताः ये वृक्षेषु तत्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतिरभिषिकासक्तवर्धिनः ये अन्येषु विविध्यन्ति पात्रेषु बुधोजनानो ये पथाम्बधिरक्षजायिलभृता युयुधः ये तीर्थानि प्रचरन्ति सृगावन्तो निषङ्गिणः य एतावन्तस्य भूयागुंसस्य दिहो रुद्रावितस्थिरे येषागं सहस्रयो जने वधन्वान् जन्मसि मोर्ध्वेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं वातो दश प्राचेर्दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोर्धास्तेभ्यो नमस्ते नो मृडयन्तु देवं विष्णोश्च नो द्वैतदं भूरिं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीमामृता विश्वाभवना विवेच तस्मै रुद्राज नमोऽस्तु ये ते सहस्रमणितं पाशा मृत्योमर्त्याज हन्तवे तान् यज्ञस्य मायजा सर्वान् वडजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरतिरुद्रोमा विशान्तकः येनान्येनाप्याजस्व नमो रुद्राज विष्णवे मृत्युर्मे पाहि सदाशिवों सर्वापमृत्युर्नश्यतु आयुर्वर्धतां दीर्घमायुः ऊर्च मे सुनृता च मे पर्यश्च मे रथश्च मे घृतं च मे मधु च मे शक्तिश्च मे पुष्टिश्च मे जैत्रं च मे औद्भिद्यं च मे रयिश्च मे राजश्च मे पुष्टं च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भोजश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूजवाश्च मे अन्नं च मे क्षिश्च मे व्रीहरिश्च मे जवाश्च मे माचाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामका निवारा अस्माच्च मे नमः पार्वतीपतये हर हर महादेव वामदेवाय नमः स्थानं समर्पयामि वामदेवाय नमः स्थानं समर्पयामि ज्येष्ठाय नमः वस्त्रार्थमक्षतां समर्पयामि श्रेष्ठाय नमः उपवीतार्थमक्षतां समर्पयामि कालाय नमः गन्धं समर्पयामि कलविकरणाय नमः इत्यक्षतां समर्पयामि बलाय नमः धूपमाघ्रापयामि बलप्रमथनाय नमः बलाय नमः धूपमाघ्रापयामि बलप्रमथाय नमः दीपं दर्शयामि सर्वभूतदमनाय नमः नैवेद्यं బయట పెట్టేస్తున్నా బాబాయ్ సర్వభూతదమనాయ నమః నైవేద్యం అక్కడ పెట్ట सांग सपरिवार श्री सुभद्रा समेत प्रसन्नांजनेय स्वामिने नमः सज्जस्कालपुत्रार्थं नारिकेल सकलान् निवेदयामि ओम प्राणाय स्वाहा प्राणाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा मध्ये मध्ये पानीं समर्पयामि तो वृक्षालयामि पादो वृक्षालयामि शुद्धाचमनं समर्पयामि मनोन्मनाय नमः ताम्बूलं समर्पयामि अनघोरेभ्य इति नीराजनम् अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते रुद्ररूपेभ्यः नीराजनं दर्शयामि नीराजनानन्तरं शुद्धाचमनीयं समर्पयामि अरे कुछ पक्का नीराजनं दर्शयामि शुद्धाचमनीयं जय बोलो राम भक्त हनुमान की जय पुरुषार्थ महादेवार्थ सुवर्ण दिव्य मंत्र पुष्पांजलि समर्पयामि प्रार्थना